ॐ श्रीसूर्यनारायणाय नमः अच्युतानन्दगोविन्दनामोचरणभेषजात् नश्यन्ति सकलारोगः सत्वं सत्वं पदाम्यहं शरीरे भूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः सुमीनाक्षिपते शम्भो सोमसुन्दरनायका इमापदमुत्पन्ना मधीयां नाशयप्रभो षण्णशिथिलाश्च भीतः घोरेषु च व्यादिषु वर्तमानः सङ्कीर्त्य नारायणशब्दमात्रं विमुक्तदुःखा शुकिनो भवन्ति बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं पञ्चापगेश जलेष प्रणताति हरेति च जपेन्नामत्रयं नित्यं पुनर्जन्म स विद्यते अपस्मारकुष्टक्षया सह प्रेमेह ज्वरोन्माधगुल्मादिरोगमहन्तः पिसाचौश्च सर्वे भवत्पत्रभूतिं विलोक्या द्रवं ते <गण्णाग>